श्री भोजन्मतलिदेवताभ्यः प्रातःकालिकपूजावशे शुद्धोदकस्नानं समर्पयामि शुद्ध आचमनं समर्पयामि మీ చేతులను అక్షతలు వేయండి అమ్మవారి మీద అక్కడ గౌరవం वस्त्रं समर्पयामि गन्धं समर्पयामि श्रीचन्दनं समर्पयामि भोगादि परिमलवासन द्रव्याणि समर्पयामि अरुद्राचरणं समर्पयामि गन्धर्वगणं समर्पयामि सुगन्धद्रव्याणि समर्पयामि पुष्पैपूर्याणि यज्ञाग्रापयामि अगरबत्ति ब्रह्मणस्पत्यभगवन्ता जगन्नाथमः आग्रसर्वगणानां देवोलम्बकर्मियतां यज्ञाग्रापयामि प्रत्यक्षनीरञ्जनशयामि धूपदीपनैवेद्यं नैवेद्यम ओम भूर्भुवस्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यन्वर्तेन प्रसिद्ध्यामि अमृतवस्तु अमृतवस्तुर्नमसि स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम ब्रह्मणे स्वाहा नमस्कारो शिव शंकराचार्य